श्री श्रीगणपतिमन्त्राक्षरावळीस्तोत्रम् श्रीदेव्युवाच विना तपो विना ध्यानं विना होमं विना जपम् अनायासेन विघ्नेशप्रीणनं वद मे प्रभो महेश्वर उवाच मन्त्राक्षरावळीस्तोत्रं महासौभाग्यवर्धनं दुर्लभं दुष्टमनसां सुलभं शुद्धचेतसाम् महागणपतिप्रीतिप्रतिपादकमञ्जसा कथयामि गणश्रोणी कर्णाभ्यामवतंसय ओङ्कारवलयाकारम् अच्छकल्लोलमालिकम् ऐक्षवम् चेतसावन्दे सिन्धुम् सन्दुक्षितस्वनम् श्रीमन्तमिक्षुजलदे अन्तरभ्युदितम् नुमः मणिद्वीपं महाकारं महाकल्पं महोदयं ह्रीप्रदेन महाधाम्ना धाम्नामीशे विभारके कल्पोद्यानस्थितं वन्दे भास्वन्तं मणिमण्डपं क्लीबर्स्यापि स्मरोन्मादकारिशृङ्गारशालिनी तन्मध्ये गणनाथस्य मणिसिंहासनं भजे ग्लौकलाभिरिवाच्छाविस्तीव्रादिनवशक्तिभिः जुष्टम् लिपिमयम् पद्मम् धर्माव्याश्रयमाश्रये गम्भीरमिव तत्राब्धिम् वसन्तम् त्रिश्रमण्डले उत्सङ्गगतलक्ष्मीकम् उद्यत्तिग्मांशुपाटलम् गदेक्षुकार्मुखरुजा चक्राम्भुजगणोत्पलै व्रीह्यग्रनिजदान्तग्रकलशीमातुलुङ्गकै णष्ठवर्णवाच्यस्य दारिद्र्यस्य विभञ्जकै एतैरेकादशकरान् मुन्मदम् परानन्दमयं भक्तप्रत्यूहव्यूहनाशनम् परमार्तप्रबोधाब्धिम् पश्यामि गणनायकम् तत्पुरुतः प्रस्फुरद्भिल्वूलपीठसमाश्रयौ रमा रमेशौ विमृशाम्यशेषशुभदायकौ येन दक्षिणभागस्थन्यग्रोधतलमाश्रितम् साकल्पम् सायुधम् वन्दे तम् साम्बं परमेश्वरं वरसम्भोगरुचिरौ पश्चिमे पिप्पलाश्रयौ रमणीयतरौ वन्दे रतिपुष्पशिलीमुखौ रममाणौ गणेशानोत्तरदिक्फलिनीतले भू उदाराभौ भजे भुवनपालकौ वलमानवपुर्ज्योतिः कडारितकगुप्तटीः हृदयाद्यङ्गषड्ढे वीरङ्गरक्षाकृते भजे रथकाण्डरुचिर्ज्योत्स्ना काशघण्डस्रवन्मदम् रुद्र्याश्लेषकृतामोदा मामोदम् देवमाश्रये दलत्कपोलविगलन्मदधारावलाहकम् संवृद्धितटिदाश्लिष्टम् प्रमोदम् हृदि भावये स कान्तिम् कान्तिलतिका परिरब्धतनुम् भजे भुजप्रकाण्डसच्छायम् सुमुखम् कल्पपादपम् वन्दे तुन्दिलमिन्धानम् चन्द्रकन्दलशीतलम् दुर्मुखम् मदनावत्या निर्मितालिङ्गनामृतम् जम्भवैरीकृताभ्यर्च्यौ जगदभ्युदयप्रदौ अहं मदद्रवाविघ्नौ हतये त्वेन संश्रये नवशृङ्गारुचिरौ द्राविणी विघ्नकर्तारौ ध्रावयेताम् दरिद्रताम् मेदुरम् मौक्तिकासारम् वर्षन्तौ भक्तिशालिनाम् वसुधाराशङ्कनिधि वाक्पुष्पाञ्जलिभिः स्तुम वर्षन्तौ रत्नवर्षेण वलद्भालातपत्विषौ वरदौ नमताम् वन्दे वसुधापद्मशेवधी शमिताधिमहाव्याधिः सान्द्रानन्दकरम्बिताः ब्राह्मादीः कलये शक्तिः शक्तीनामभिवृद्धये मामवन्तु महेन्द्राद्या दिक्पाला दर्पशालिनः श्रीगणाधीशम् सवाहायुधशक्तयः नवीनपल्लवच्छायादायादव पुरज्ज्वलं मेदस्वी मदनिश्यन्द्रस्रोतस्वी कटकोटरं यजमानतनुं यागरूपिणं यज्ञपूरुषं यमं यमवतामर्च्यं यत्नभाजा मदुर्लभम् स्वारस्य परमानन्दस्वरूपं स्वयमुद्गतं स्वयम् वेद्यं स्वयं शक्तं स्वयं कृत्यत्र याकरम् हारकेयूरमुकुटकनकाङ्गदकुण्डलै अलङ्कृतञ्च हर्तारं देवमाश्रये मन्त्राक्षरावलीस्तोत्रं कथितं तव सुन्दरी स्तमीप्सितं तेन सम्पादय शिवे शिवम् इति श्रीगणपतिमन्त्राक्षरावळीस्तोत्रम्